प्रसादनम्। ओं श्री महागणपतये नमः। देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो मदन्ते कानो मन्त्रे समूर्धन्धुहाना धेनुर्वा लक्ष्मादपदस्थितो सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोहिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। स्मृतिश्रुतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ जातवेदसे सुनवामसोमराति यतोनितः विवेकः मनस्परिषदति दुर्गान् विश्वानादे वसन्धन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयाणव्यो अस्मान् सस्यभिरति दुर्गाणि विश्वाः प्रोष्ठवृक्षे बहुलानपूर्वी भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्मिन्हुन्ननावादवितातिपरिषे अग्नेः त्रिवन्मनसा जुनानोः अस्माकं भोद्यविता तनूनाम् प्रतनाचितकं सहमानमुग्रमग्निकं भवेम परमात् सधस्तात् समस्तविदति दुर्गाणि विष्माक्षामद्देवोऽधिदुरितात्यग्निः रत्नोषिकमेद्य अध्वरेषु धनात्सहोदानव्यत्सत्ते स्वाञ्चाज्ञधनवं विभ्रयद्वास्मभ्यं गतौभगमागतस्वान् गोर्भज्यष्टमहितौनिषत्कण्डमेहन्द्रविष्णोरणसञ्चरेमान् नागस्य पक्षमधिकं वसानो वैष्णवीं लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमणपगामिनीः यस्यां हिरण्यं बिन्देयङ्गामश्वं पुरुषोऽहम् अष्टपूर्वां रथमध्यां हस्तिनाथप्रभूदिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् तां सोऽस्मितां हिरण्यप्राकारामाद्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवदत्तामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेणस्य तां त्वां वृणे। आदित्यवर्णे तपसोऽधु जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानि दन्तु मायान्तरायाश्च वाक्याः लक्ष्मीः उपैतु मां देवसः कीर्तिश्च मणिना सह प्रातर्भूतोऽस्मि राश्वेऽस्मिन् कीर्तिमर्दं दधातु मे श्रुतिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्ध्यं च सर्वाण्यन्नत मे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्गरीषिणीः ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम् मनसः काममागोतिं वातः पश्यमधीमहे पशूनां रूपमन्नत्वमहि श्रेष्ठयताङ्गिषः तद्धमेन प्रजा भूतामहि सम्भवतद्धमाम् इदं वाचय मे कुले मातरं पद्ममालिनीम् आपस्तुजं दुःस्निग्धानि चित्रीतवस मे गृहे विसुदेवीं मातरं श्रियं वाचय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यःकरणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमणपगामिनीः यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वाहन् विन्देयं पुरुषाणहं महादेव्ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थेदेते व्रजतेऽद्यमन्नादमन्नाद्यायादधे आयङ्गो कृष्णरत्नमेधसनन्मातरं पुनः पितरं च त्रयन् शिवः त्रिगुंसद्धामभिरासति वाक्पतङ्गाय शुश्रिगे प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना यक्षन्महिषस्सुवः यद्वाः क्रुद्धः परोपमन्युना यदवृत्या सुकल्पमग्ने तत्तवपुनस्तोद्धीपयामसि यत्ते मन्यपरोक्तस्य पृथिवीमणुगध्वजे आदित्या विश्वे तद्देवावसवश्च समाभरन् मनो ज्योतिर्जुहतामाज्यं विच्छन्नं यज्ञकं समिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवाः
इहमादिगन्ताम् सप्तते अग्ने समिधः सप्तजिह्वा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा इदन्ति सप्तयोनिराप्नस्वाघृतेन पुनरोर्जानिवक्तस्य पुनरग्न इषा पुनर्नक्त्वा हि विश्वतः सहरय्यानिवक्तस्वाग्नेभिन्नस्वधारिका विश्वप्निया विश्वतत्परे लेखत्सदेन आदित्या आद्यञ्जुषाणादिगन्तके तत्सकेत सुकेतस्तेन आदित्या आद्यञ्जुषाणादिगन्तविवस्वागं वजगद्देवदोदस्तेन आदित्या आद्यञ्जुषाणादिगन्तो प्रातरज्ञं प्रातरिन्द्रकं भवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातःसोममुदरुद्रकं भवेम प्रातर्जितं भगमुद्रकं भवेम वयं पुत्रमदितेर्यो विधत्या आर्द्रस्यं मन्यमानस्तिरश्चित राजादित्यं भगं रक्षीत्याः भगप्रणयतर्भगसत्यराधः भगेमान्दियमुदवदकन्नः भगप्रणोजनयगोभिरश्वैः भगप्रणुभन्धुवन्तस्याम उतेदाने भगवन्तस्याम उत प्रतिद्रौतमध्ये अह्नाम् उतोदिता भगवन्सूर्यस्य वयं देवानागं सुमतौ स्याम भग एव भगवागम् अस्तु देवाः तेन वयं भगवन्तस्याम दन्त्वा भग सर्वयज्ञो हवीमे सनो भगपुरयेता भवेह समध्वरायः शिशोणमन्त रथिक्रावे वसुषगे पदाय अर्वाचीनं पशुपितं भगन्नः पथमिवाश्वावाजिन आवहन्त अश्वावतीर्गोमतीर्न उषासः वीरवते सुखमुत्सन्तु भद्राः घृतं दहाना विश्वतः कपीनाः यूयं पाकस्तस्य सदानः व्योमाग्ने भागिनकं सन्तमथा भागं चिकीर्षति अभागमग्ने तङ्कुरु मामग्ने भागिनं कुरु भाग्यदेवतायै नमः मेधादेवी जुषमाणान् आदाः विश्वाचे भद्रासु मनस्यमाना प्रयाजिष्ठारतमानान् हृत्ताः बृहद्गुदेम विदते सुवीराः प्रयाजिष्ठर्षद्भवदते विच्छया ब्रह्मा गतश्रीहृतद्वयाः त्वयाजिष्ठश्चित्रं विन्दते वदतानो जयस्वद्रविणो न मेधे मेधां मयिन्द्रो दधातु मेधां देवी सरस्वती मेधां मे अश्विना उभावा दत्तां पुष्करस्रजा अक्षरासुजया मेधागं भुवे जन्मनः दैवीं मेधा सरस्वती कामाहं मेधा सरधर्षदा स्वाहा कामाहं मेधा सरधर्षरो बाहिरण्यवर्णा जगतीजगम्या ऊर्जस्वती जगता भिन्नमाना कामाहं मेधा प्रतीकाधिषन्तां मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु जुष्टो वाचो भूयासं जुष्टो वाचस्पतये देवि वाक् यद्वाचा मधुमस्तस्मिन्माधा स्वाहा सरस्वत्यै षण्णो मित्रशं वरुणः षण्णो भवत्वर्यमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतो तद्वक्तारमवतो अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 षण्णो मित्रशं वरुणः षण्णो भवत्वर्यमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत तद्वक्तारमावीत आवीन्माम् आवीद्वक्तारम् ॐ शान्तिः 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 सहना भवतो सहनो भुनक्तो सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 नमो वाचे याचोदितायाचातस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामामृषिको मन्त्रकृतो मन्त्रपतयस्वरा कुर्माहमृषीः मन्त्रकृतो मन्त्रपतीं परातां वैश्वदेवीं वाचमध्याचकम् शिवामदस्ताञ्जुष्टाहं देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रस्य सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणं मे प्रजायै पशूनां भूयासोपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्योर्मापादम्
प्राणापानो मामाहारक्षं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतेन्द्रेभ्यो वाचमुद्यादिकम् पुरुषेण्याहं मनुष्येः भक्तं मा देवाः अवन्तु शोभाये पितरोऽनुमदन्तो ॐ शान्ति शान्ति शान्तिः संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये श्रीः स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातुभेषजम् षण्णो अस्तद्विपतेः सञ्चतुष्पते ॐ शान्तिः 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 हिरण्यवर्णाश्रियः पावकायासुजातः कस्यपो यास्न्द्रः अग्नीया गर्भं ददरे विरूपास्तान आपश्यद्यस्वना भवन्तो यासाकं राजा वरुणो याति मध्ये सत्यान्विते रवश्चिञ्जनानां मधुसुरश्रियोयाः पावकास्तान आपश्यद्यस्वना भवन्तो यासाहं देवादिविगृह्णन्ति भक्षण्यान्तरिक्षे बहुधा भवन्ति याः पृथिवेऽम्बयसो नन्दिशक्रास्तान आपश्यद्यस्वना भवन्तो शिवेन मातक्षुषा पश्या पश्यतया तनवोपस्पशं मे सर्वागम् अग्नेकं रक्षहुतो हवे मामैवर्च बलमो जान्धत्ता पवमानस्सुवर्जनः पवित्रेण विदर्शनेः यः पोतासु पुनात्मा पुनन्तमादेव जनाः पुनन्तमनबोधिया पुनन्तविश्व आयुवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यते अग्ने कृत्वा स्ततो गुम्रणो यत्ते पवित्रमर्चिषि अग्ने विदगमन्तरा ब्रह्मतेन पुनेमहे उपाभ्याहं देवसविदः पवित्रेण तपेन च इदं ब्रह्म पुनीमहे ऐश्वदेवी पुनती देव्याजाः ते यस्ये भक्त्वे तनवो वेदपृष्ठाः तयामदन्तशतमाद्येषु वयज्ञस्यामुपतयोरयीनां वैश्वानरो रक्षहन्मा पुनातो वातः प्राणेन शिरोमयो भूः या वा पृथिवी पयसापयोभिः कृतावरी यज्ञे मा पुनीताम् बृहद्रसविदस्रुभिः वरचित्तैर्देवमन्नभिः अग्नेरक्षैः पुनाहिमा येन देवा पुनत येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभ्यः संवृजगं रसं सर्वगं सपोतमश्नाति त्वरिदं मा दर्शना पावमानीर्यो अध्येति ऋषिभ्यः संवृजगं रसं तस्मै सरस्वती दुहे क्षीरगं सप्रमदोदहं पावमानी स्वस्तगिनीः सुदुघाहि पयस्वतीः ऋषिभ्यः संवृतो रसः ब्राह्मणे श्रुमृगं हितं पावमाने कृशन्तनः इमैरपमथो अमुं कामान् समभ्यजन्तुनः देवीर्देवी समाभृताः पावमाने स्वस्तयनेः सुदुघाहि गतश्रुतः ऋषभः संवृतर्षः ब्राह्मणे श्रुमृगं हितं येन देवा पवित्रेण आत्मानं फलदेवताः तेन सहस्रधारेण पावमान्यः पुनन्तु मां राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनेमहे इन्द्रस्य नीति सहमा पुनात सोमस्वस्यावरुणसमीच्या यमो राजाः प्रपुनाभिः पुनातु मां जातवेदामोर्जगञ्जा पुनातो भूर्भुवस्सुवः तच्छंयोरावृणेमहे गातिं यज्ञाय गातिं यज्ञपतये देवेः स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातुभेषजं षण्णो अस्तद्विपदेः सञ्चतुष्पदे ॐ शान्तिः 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 षण्णो वातः पवतां मातरिश्वासन्नस्तपतिसूर्यः अहानिशं भवन्तु नः सगं रात्रिः प्रतिधीयतां समशानोऽद्यमादित्यवदेतुनः शिवानश्यन्तमाभवसुमडीकादरस्वती माते व्योमसन्दृशि इडागी वास्तु शिवास्तमध्वाः स्तमन्तो भूयास्तमावास्तो जिस्मस्य वास्तस्य भूयाद्योः स्मान्वेष्टिगिञ्च विगन्दुष्मः प्रतिष्ठासु प्रतिष्ठावन्तो भूयास्त्वमा प्रतिष्ठाया चस्मस्य प्रतिष्ठस्य भूयाद्योः स्मान्वेष्टिगिञ्च विगन्दुष्मः आवातवाहि भेषजं विवातवाहि यद्रपः तुगं हि विश्वभेषजो देवानां दूत ईयसे द्वाविमो वातो वात आसिंहोरापरापतः लक्षं मे अन्य आवातपराण्यो वात यद्रपः यदतो वातते गृहेऽनुपस्थितधर्षितः ततो नो देह जीवसे ततो नो देह भेषजं ततो नो मह आवह वात आवात भेषजं शम्भोत्मयो भोर्नो हृते प्रण आयोगं ददार्शते इन्द्रस्य गृहोदितं प्रपद्येत विश्वास्वः सहजं मे अद्भुतेन भूप्रपद्ये भुवप्रपद्ये भुवप्रपद्ये भूर्भुवस्वप्रपद्ये वायुं प्रपद्ये नाहत्तां देवतां प्रपद्ये स्माघनाघनं प्रपद्ये प्रजापते ब्रह्मघोषं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं उर्वन्तरं बृहदग्नयः पर्वताश्च ये आपातस्तस्याः सीमान्तयाः स्वस्याः स्वस्तिमानसानि प्राणापानो मृत्योर्मापादं प्राणापानो मामाहाचक्तं मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां
मयि प्रजां मयि इन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु तुभिरक्तिभिः परिपादमस्मान् दृष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिसिन्धः पृथिवी मुदज्जौः कयानश्चित्रा भवतीति सदावतस्सखा कया चिष्ठया वृता कस्त्वादित्यो मदानामघं हृष्टो दस्सन्दुसः दृढादिदाशुषे वशो अभीषणसखीनां हृदावृतॄणां शतं भवा सूतिभिः पयस्सु पर्णापसेदरिन्द्रं प्रियमेधार्षिगौनाथमानाः अपद्वान्तमोहुर्निः बोधचक्षन्मध्यस्वानुतगेव बद्धान् षण्णो देवीरभट्टय आपो भवन्तु पीतिकेः संयोरभिश्रवन्तु नः ईशानावार्याणां छगन्ते स्पर्शमेनाम् अपोयाजानुधेषितम् सुमित्राण आपोषिगस्सन्धुकर्मित्रास्तस्मै भूया सर्योऽस्मात् द्वेष्टिगिञ्च वयम् दुष्मः आपोषष्टामयो भुवस्तानवोर्जे दधादन महेरणाय चक्षुषे यो वश्यपितमोर्धस्तस्य भातिगते हनः उशतीरिवमातरः तस्मारङ्गमाबुवो यस्य क्षयाय जिन्वथ आपो जनयथा जनः पृथिवी शान्ता शाग्निना शान्ता सामे शान्ता शुशकं समगितो अन्तरिक्षकं शान्तं तद्वायुना शान्तं तन्मे शान्तकं शुशकं समगितो यौ शान्ता सादित्येन शान्ता सामे शान्ता शुशकं समगितो पृथिवी शान्तिरन्तरिक्षकं शान्तिर्जौ शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिः ओषधयः शान्तिर्वनस्पतयः शान्तिर्गौ शान्तिः तथा शान्तिरग्निः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मयः शान्तिः तयाहगुं शान्त्या सर्वशान्त्यामत्यं द्विपते चतुष्पते शान्तिं करोमि शान्तिर्मयः शान्तिः ये हस्रेश्चक्रेश्च दुःसुतपो मेधा प्रदृष्टा श्रद्धा धर्मश्चैतानि मोत्तिष्ठन्त मनोत्तिष्ठन्त मामाश्रीः चक्रेश्च दुःसुतपो मेधा प्रदृष्टा श्रद्धा सत्यन्धर्मश्चैतानि मामाहाशुषुः उदायुषा स्वायुषो दोषधीनागं रसेनोत्पर्जन्यश्मेणोऽधस्ता अमृतागं अनो तक्षक्षर्देवहितं पुरस्ताः शुक्रमुच्चरते पश्येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं भवाम शरदशतकं शृणुवाम शरदशतं प्रभ्रवाम शरदशतमतीतास्याम शरदशतं जोक्षसूर्यं दृशे यौदगान्महतोऽन्वाहद्विभ्राजमानस्वरिरः समध्या समावशभो लोहिताक्षस्तोर्योल्पश्चिन्मनसा पुनातो ब्रह्मणश्चोदन्नस ब्रह्मण आनेस्तो ब्रह्मण आपपणमसि धारितेयं पृथिवीं ब्रह्मणा महेधारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीकं सुदेवाङ्गितहं वेदहं धारयामि मामद्वेषो दिविसृसते मेधामणिषेमाभिषताकं समीचे भूतस्य भव्य स्यावरुद्धे सर्वमायुरयाणि आभर्गेर्भर्गदतो नभो नमाप्याये हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रा रजासि भूयस्तभाजो अधते स्याम ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्तिः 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 अमृताभिषेकोऽस्तु।